ॐ श्रीगणनायकाष्टकम् एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशकलं मौलौ वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं कामरूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्वा सिद्धविद्याधरैः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणनाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुरर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं च विघ्नराजं च धूम्रवर्णं तदाष्टमम् नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्चयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्चयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः।